संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम सप्तमी विभक्ति के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में भी हम अन्य कई संदर्भ देखेंगे जिनमें सप्तमी विभक्ति का प्रयोग हुआ है। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं सप्तमी विभक्ति विषये ज्ञातवन्तः। तस्य किञ्चिदिव पुनस्मरणं कुर्मः। यथा विद्यालये शिक्षकः अस्ति, ग्रामे पिता अस्ति, कार्यालये कर्मकराः कार्यं कुर्वन्ति, वाटिकायां पनसवृक्षाः सन्ति, नद्यां किञ्चित् जलम् अस्ति। एतादृशानि वाक्यानि सप्तमी विभक्ति सहित वाक्यानि। एतादृशानि वाक्यानि वयमपि इदानीं वदामः। अस्तु वा? कोशे धनम् अस्ति, रणरंगे शूराः सन्ति, गृहे यानानि सन्ति, कृष्णफलके अक्षराणि सन्ति, देहल्यां वाजपेयी महोदयः अस्ति, पाठशालायां पाठकः अस्ति। उत्तमम्। पुस्तके चित्राणि सन्ति, गुरुकुले वयं वासं कुर्मः, वृक्षे बहवः मर्कटाः सन्ति, नगर्यां प्रजाः सन्ति, पाकशालायां महिलाः पाकं कुर्वन्ति, कूप्यां जलम् अस्ति। विषय सप्तम्याः उदाहरणानि स्मरन्ति वा? वदन्तु। गणिते मम विशेषासक्तिः वर्तते। अस्तु, समीचीनम्। मम क्रीडायां बहु आसक्तिः अस्ति। उत्तमम्। मम संस्कृते प्रीतिः अस्ति। मम प्राचीनविद्यायाम् अभिरुचिः अस्ति। स्निह्यति इत्यस्य शब्दस्य प्रयोगे अपि सप्तमी विभक्तिः भवति इति जानन्ति खलु? वदन्तु। अहं बाले स्निह्यामि, रामः गोविन्दे स्निह्यति, महाराजः प्रजासु स्निह्यति, मूर्खः सज्जने न स्निह्यति। उत्तमम्। इदानीं विश्वसिति इत्यस्य प्रयोगे अपि सप्तमी विभक्तिः भवति इति वयं कानिचन उदाहरणानि पश्यामः। यथा अत्र विश्वसिति इति क्रियापदमस्ति। तथैव अधिकारी इत्यपि अस्ति। अधिकारी कर्मकरेषु विश्वसिति। एवम् एकम् उदाहरणम् उक्तवान्। एवमेव एतस्य अपि सप्तमी विभक्तिः भवति इति वयं जानीमः। तस्य अभ्यासं सम्यक् कुर्मः। वदन्ति वा भवन्तः? वदन्तु। विश्वसिति, शिक्षकः छात्रेषु विश्वसिति, प्राचार्यः शिक्षकासु विश्वसिति। शिक्षिकाः इति स्त्रीलिङ्गे अस्ति, अतः रूपं शिक्षिकासु। सर्वे वदन्तु। प्राचार्यः शिक्षिकासु विश्वसिति, भ्राता भगिनीषु विश्वसिति। भगिनीषु स्त्रीलिङ्गे अस्ति, अतः भगिनीषु। पुनः वदन्तु। भ्राता भगिनीषु विश्वसिति। उत्तमं। प्रथमवाक्यं वदन्तु। अधिकारी कर्मकरेषु विश्वसिति। विश्वसिति इति क्रियापदं स्वीकृत्य कानिचन वाक्यानि वदन्ति वा? वदामः। वदन्तु। धनिकः धनिकेषु विश्वसिति। दुष्टः सज्जनेषु न विश्वसिति। उत्तमम्। अहं मित्रे विश्वसिमि, सज्जनः शत्रौ अपि विश्वसिति। उत्तमम्। विश्वसिति
जब इस क्रियापद का प्रयोग किया जाता है तब सप्तमी विभक्ति का प्रयोग होता है, जैसे धनिकः धनिकेषु विश्वसिति। दुष्टः सज्जनेषु न विश्वसिति। सज्जनः शत्रौ अपि विश्वसिति। निपुणः चतुरः कुशलः इत्येतेषां शब्दानां प्रयोगे कस्मिन् निपुणः कस्मिन् चतुरः कस्मिन् कुशलः एतेषामपि सप्तमी विभक्तिः भवति। यथा बालकः क्रीडायां निपुणः। कुत्र निपुणः? क्रीडायां निपुणः। बालिका चित्रकलायां चतुरा। कुत्र चतुरा? चित्रकलायां चतुरा। समीचीनम्। एवं एतादृश उदाहरणानि विशेषतया वयम् अभ्यस्यामः। अत्र निपुणः कुशलः इति शब्दप्रयोगः कृतः अस्ति। अतः ते कस्मिन् विषये निपुणाः? तेषां शब्दानां सप्तमी विभक्तिः भवति। सः काव्येषु निपुणः। रमेशः शास्त्रेषु कुशलः। एवं यत्किमपि नाम योजयन्तु, एतेषां सप्तमी विभक्ति रूपाणि अपि वदन्तु। वदन्ति वा? गोविन्दः काव्येषु कुशलः। नागराजः शास्त्रेषु निपुणः। नटेशः कार्येषु कुशलः। सुश्रुतः कलासु कुशलः। रविः विद्यासु निपुणः। गणेशः क्रीडासु कुशलः। अजेयः काव्येषु कुशलः। श्रीवत्सः शास्त्रेषु कुशलः। विनयः कार्येषु कुशलः। रविवर्मः कलासु कुशलः। रविवर्मा। पुनः वदतु। रविवर्मा कलासु कुशलः। चिन्मयः क्रीडासु कुशलः। वाचस्पतिः विद्यासु निपुणः। निपुणः, कुशलः, चतुरः इत्यादि शब्दों के प्रयोग में भी सप्तमी विभक्ति का प्रयोग होता है, जैसे रविः विद्यासु निपुणः। गणेशः क्रीडासु कुशलः। रविवर्मा कलासु कुशलः। चिन्मयः क्रीडासु कुशलः। वाचस्पतिः विद्यासु निपुणः। एतावता सप्तविभक्तीनामपि रूपाणि ज्ञातवन्तः। संबोधन विभक्तिः अपि अस्ति, परन्तु संबोधनं पृथक् विभक्तिः नैव। एतस्याः उपयोगः कदा भवति? एकः दूरे अस्ति, अन्यत्र पश्यन् अस्ति, आभिमुख्यं सम्पादनीयं। तदा वयम् आह्वानं कुर्मः, रे बालका अत्र आगच्छतु। एवम् आह्वानं कृत्वा आभिमुख्यं सम्पादयामः। एतस्मिन् सन्दर्भे संबोधन विभक्तेः उपयोगः भवति। वयं जानीमः संस्कृते विभिन्न अन्ताः शब्दाः सन्ति इति। अकारान्तस्य शब्दस्य रूपं हे बालक, हे मित्र, हे वीर, हे शिक्षक इत्यादीनि भवन्ति रूपाणि। वयमपि इदानीं पत्रकं दृष्ट्वा विशेषतया अभ्यासं कुर्मः। अत्र अकारान्तशब्दाः एव सन्ति। एतेषां संबोधनरूपाणि वयं जानीमः। यथा हे कृष्ण भवान् कुत्र गच्छति? एतादृशानि वाक्यानि भवन्तः वदन्ति वा? अत्र एकं सौलभ्यमपि अस्ति। अकारान्तशब्दानां संबोधनरूपे विसर्गः न भवति। कृष्ण, महोदय, आचार्य, बालक इत्यादीनि रूपाणि भवन्ति। एतत् स्मरन्तः भवन्तः संबोधनवाक्यानि वदन्ति वा? वदन्तु। हे कृष्ण क्रीडार्थं गच्छतु।
हे महोदय पुस्तकं ददातु। हे आर्य भोजनार्थम् आगच्छतु। हे बालक अत्र आगच्छति किम्? हे यात्रिका मां पश्यतु। रे गोविंद कुत्र गच्छति? उत्तमम्। हे देव मां रक्षतु। आचार्य मां पाठयतु। सैनिका युद्धार्थं सिद्धो वा? सेवक प्रकोष्ठं मार्जयतु। वामन विमानं पश्य। भो राम माम् उद्धर। संबोधन विभक्ति प्रथमा विभक्ति ही है, लेकिन इसके रूपों में थोड़ा परिवर्तन होता है। अकारांत पुल्लिंग और नपुंसकलिंग शब्दों के संबोधन विभक्ति रूप बड़ी सरलता से जाने जा सकते हैं। इन शब्दों के प्रातिपदिक रूप ही संबोधन विभक्ति के एक वचन के रूप होते हैं। जैसे रामा, यह प्रातिपदिक है, इसका संबोधन रूप भी यही है। अकारांत शब्दानां संबोधन रूपाणि ज्ञातवन्तः। एवमेव आकारांत स्त्रीलिंग शब्दाः सन्ति, तेषां संबोधन रूपं कथं भवति? उदाहरणार्थं राधा, लता, सीता इत्यादयः आकारांत स्त्रीलिंग शब्दाः सन्ति। एतेषां संबोधन रूपं लते, सीते, राधिके एवं भवन्ति। तदा वाक्यानि कथं भवन्ति? हे राधिके कुत्र गच्छति? हे सीते मम गृहम् आगच्छतु। हे लते गृहपाठं लिखितवती वा? एवं वाक्यानि भवन्ति, संबोधन रूपाणि अपि भवन्ति। भवतां साहाय्यार्थम् अहं पत्रकं स्थापयामि, तस्य उपयोगं कृत्वा भवन्तः वाक्यानि वदन्तु। अत्र आकारांत स्त्रीलिंग शब्दानां संग्रहः अस्ति। संबोधन रूपाणि अपि जानन्ति। क्रमशः एकैकम् उपयुज्य वाक्यानि वदन्तु। वदतु। हे अध्यापिके मह्यं पाठं करोतु। हे मान्ये फलं खादतु। हे राधे भोजनं करोतु। हे महोदये किञ्चित् जलं ददाति वा? हे अनुजे मम गृहं प्रति आगच्छतु। हे गंगे मां पावनं करोतु। अग्रजे लेखनीं ददातु। मोनिके मां पश्यतु। राधे मातरम् आह्वयतु। अनुजे भक्ष्यं कुत्र स्थापितवती? हे अध्यापिके मां प्रबोधयतु। दीपे हसतु। आकारांत स्त्रीलिंग शब्दों के संबोधन एक वचन में सिर्फ आ के स्थान पर ए होता है। जैसे सीता, सीते, राधा, राधे, लता, लते। आकारांत शब्दानां संबोधन रूपाणि ज्ञातवन्तः। श्रीमन् ईकारान्त शब्दानां संबोधन रूपाणि कथं भवन्ति? उत्तमः प्रश्नः। ईकारांत शब्दानां संबोधन रूपेषु कश्चन विशेषः अस्ति। ईकारांत शब्दाः के? गौरी, नदी इत्यादयः शब्दाः सन्ति। एतेषां संबोधन रूपेषु कश्चन विशेषः अस्ति। यथा गौरी इति ईकारांत शब्दः संबोधन समये हे गौरी अत्र आगच्छतु। कश्चन विशेषः लक्षितः वा? गौरी इति ईकारांत शब्दः प्रथमा विभक्तौ, संबोधन रूपं तु हे गौरी अत्र आगच्छतु। एवं कश्चन विशेषः अस्ति ईकारांत शब्दानां संबोधन रूपेषु। एतत् मनसि निधाय वयमिदानीम् अभ्यासं कुर्मः। भवतां साहाय्यार्थं पत्रकं स्थापयामि। तत्र स्त्रीलिंग शब्दानां संग्रहः अस्ति, ईकारांत स्त्रीलिंग शब्दानां। तद्दृष्ट्वा वाक्यानि क्रमशः वदन्तु। वदन्ति वा? गौरी, मालिनी,
इत्यादयः ईकारान्तशब्दाः अत्र सन्ति। प्रथमा विभक्तिरूपाणि एतानि। एतेषां सम्बोधनरूपं कथं भवति? गौरी एवं भवति। इदानीम् अहम् अत्र पठामि क्रमशः। भवन्तः सम्बोधनरूपाणि वदन्तु। वदन्तु। गौरी, मालिनी, पुत्री, मालती, भगिनी, सखी, पार्वती, जननी। उत्तमम्। इदानीं क्रमशः वाक्यानि वदन्तु। भगिनी मम लेखनीं ददातु। सखी तत् पुस्तकं ददातु। हे पार्वती, भरतनाट्यं करोति वा? पुनः वदतु। हे पार्वती, भवती भरतनाट्यं करोति वा? पार्वती, जलं स्वीकरोतु। हे मालती, तत्र न गच्छतु। पुत्री, अग्रे मां पालयति वा? जननी तत्र किं करोति? पुत्री मां भोजनं ददातु। पुत्री, मह्यं भोजनं ददातु। पुनः वदतु। पुत्री मह्यं भोजनं ददातु। गौरी कृपया जलं यच्छतु। सखी कृपया कषायं पिबतु। देवी मह्यं वैराग्यं देहि। जननी मां पालय। ईकारांत शब्दों के संबोधन एक वचन में दीर्घ अक्षर के स्थान में ह्रस्व हो जाता है। जैसे पार्वती, पार्वती, मालती, मालती, नलिनी, नलिनी। भवन्तः एतं श्लोकं जानन्त्येव। समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। एतस्मिन् श्लोके बहूनि संबोधनरूपाणि सन्ति। समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यम् इत्यादीनि सन्ति। एतादृशानि बहूनि सुभाषितानि उपलभ्यन्ते संबोधनरूपयुक्तानि। ज्ञातं वा? इकारान्त पुल्लिंग शब्दानां संबोधनरूपम् एवं भवति। हरिः, हरे, गिरिः, गिरे इत्यादीनि रूपाणि भवन्ति। एवमेव उकारान्त शब्दानां रूपाणि एवं भवन्ति। प्रभुः, प्रभो, साधुः, साधो एवं रूपाणि भवन्ति। भवतां सौलभ्यार्थम् अहं पत्रकं स्थापयामि। अहं प्रथमा विभक्तेः रूपं पठामि। भवन्तः तेषां संबोधनरूपं वदन्तु। हरिः, कविः, कपिः, रविः, गिरिः, अतिथिः। उकारान्त शब्दानां संबोधनरूपमपि चिन्तयन्तः वदन्तु। गुरुः, बन्धुः, क्रीडालुः, साधुः, शिशुः, प्रभुः। इदानीम् इकारान्त शब्दानां वा उकारान्त शब्दानां वा संबोधनरूपाणि उपयुज्य वाक्यानि वदन्तु। वदतु। प्रभो मां रक्षतु। रवे वाक्यं वदतु। कवे अत्र आगच्छतु। अतिथे दूरदर्शनं पश्य। साधो अत्र न आगच्छतु। शिशो न रोदतु। शिशो रोदनं न करोतु। पुनः वदतु। शिशो रोदनं न करोतु। हरे तत्र पश्यतु। क्रीडालो सम्यक् क्रीडतु। हे शम्भो माम् अनुगृह्णातु। क्रीडालो शीघ्रं धावतु। रवे कदा परीक्षा प्रचलति? बन्धो तदा तदा मम गृहं प्रति आगच्छ।
इकारांत और उकारांत शब्दों के संबोधन रूप अब आप लोग जान गए होंगे। अहम् इदानीम् एकां कथां वदामि। पुरातनकाले सृञ्जयः नाम महाराजः आसीत्। तस्य एका पुत्री आसीत्, परन्तु पुत्रः न आसीत्। अतः पुत्रं कामयमानः महाराजः बहून् ब्राह्मणान् बहुकालपर्यन्तं सेवितवान्। सन्तुष्टाः ब्राह्मणाः नारद महर्षिं पुत्रप्रदानार्थं प्रार्थितवन्तः महाराजस्य कृते। नारद महर्षिः अपि महाराजस्य समीपम् आगत्य, महाराजा, भवान् कीदृशं पुत्रम् इच्छति इति पृष्टवान्। महाराजः अपि सन्तुष्टः जातः। सः चिन्तितवान्, नारद महर्षिः अवश्यं पुत्रं ददात्येव। अहम् ईदृशं पुत्रं पृच्छामि, सः धनमपि आनयेत्, तादृशं पुत्रम् अहम् इच्छामि इति चिन्तयन् नारद महर्षिं प्रार्थितवान्। महर्षे, मम एतादृशः पुत्रः भवतु, सः आरोग्यवान् भवेत्, सः आयुष्मान् भवेत्, सुन्दरः भवेत्, एतेन सह अन्यदपि विशिष्टम् आवश्यकम् अस्ति मम। तस्य विष्ठा, निष्ठीवनं, कफः, मूत्रं सर्वमपि स्वर्णमयं भवेत् इति महाराजः नारद महर्षिं प्रार्थितवान्। नारद महर्षिः किञ्चित् कालं विचिन्त्य तथास्तु इति उक्तवान्। गच्छता कालेन महाराजस्य एकः पुत्रः जातः। वरानुसारं शिशोः विष्ठा, निष्ठीवनं, कफः, मूत्रं सर्वमपि स्वर्णमयमासीत्। एवं महाराजस्य प्रासादे सुवर्णस्रोतः एव प्रवहति स्म। अतः राजप्रासादे स्तम्भाः अपि सुवर्णमयाः जाताः, भित्तयः अपि सुवर्णमयाः जाताः, वितानमपि सुवर्णमयं जातम्। एवं महाराजस्य वैभवम् अत्यद्भुतम् आसीत्। शिशोः दर्शनार्थं बहवः आगच्छन्ति स्म। सुवर्णमिव सृजति एषः शिशुः इति चकिताः प्रजाः आगत्य पश्यन्ति स्म। चोराः अपि द्रष्टुमागताः। राजकुमारस्य अपहरणार्थं चोराः योजनां कृतवन्तः। एकस्यां रात्रौ बालकं चोरितवन्तश्च। बहु सुवर्णानि ते अलभन्त। तत्रान्तरे महाराजः स्वपुत्रस्य अन्वेषणार्थं राजभटान् सर्वत्र प्रेषितवान्। अत्र चोराः अपि राजकुमारस्य रक्षणे असमर्थाः वयं भवामः इति चिन्तितवन्तः। तत्कारणतः ते राजकुमारं मारयितुमेव योजनां कृतवन्तः। ते चिन्तितवन्तः, राजकुमारस्य शरीरे बहु सुवर्णमस्ति, यतः प्रतिदिनं सुवर्णमेव बहिः प्रेषयति। अतः वयं युगपदेव सुवर्णं बहु प्राप्स्यामः इति ते चिन्तितवन्तः। रक्षणमपि कष्टमिति चिन्तितवन्तः। अतः ते राजकुमारं मारितवन्तः। परन्तु शरीरं मांसास्थिमयमेव आसीत्, सुवर्णं नासीदेव। एवं चोराणाम् अत्याशा भग्ना जाता। महाराजस्य आशा अपि भग्ना एव जाता। पुत्रः एव नष्टः जातः, सुवर्णमयः पुत्रः एव नष्टः जातः। एवं अत्याशा न करणीया, अतिलोभः विनाशाय। एवं कथायाः नीतिः। कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।